गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। नमो स्मदाचार्य परंपरेभ्यो नमो नमो भागवतवर्जाय नमो स्मरन्तामुकामरेभ्यो नमः श्री शिवदे नमोऽस्तु। अपराध सहस्रपादनं पतितं देव भवार्णवोदरगतिं शरणागतिं केवलमात्मसात् कुरु। अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो सर्वगुरुभ्यो नमः स्वाचार्येभ्यो नमः पूर्वाचार्येभ्यो श्री श्री भारद्वाजगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। ओम नमो वेंकटेशाय। తుమ్మిగుంటలోని స్వయంభూ సింహముఖ శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి క్షేత్రంలో ప్రతిరోజు వేద పఠనంలో భాగంగా ఈరోజు ఓం రయిర్న చిత్రాసూరో న సందృగాయుర్న ప్రాణో నిత్యో న సోనో తక్వాన భూర్నిర్ణాసి శక్తివయో న ధేనో శుచిర్విభామా ధాధారక్షేమమోకో నరర్వణో యవన పక్వో జేతా జనానాం ఋషిర్నస్తుద్ధ్వా విక్షు ప్రశస్తో వాజీన ప్రీతో వయో దధాతి दुरोगशोचिः क्रतुर्न नित्यो जायेव यो नावरं विश्वस्मै चित्रो यदभ्राट्श्वेतो न विक्षरतो न रुक्मित्वेषः समत्सुः सेनेव सृष्टामं ददात्यस्तुर्नदिद्युत्वेषप्रतीकाः यमोहजातो यमोजनित्वं जारः कवीनां बतिर्जनीनां तं वत्सराधा वयं वसत्यास्तं न गावो नक्षत्त इन्दं सिन्धुर्नक्षोदः प्रणीचीरैनोन्नवन्तगावः स्वदृश ईके ॐ वनेषु जायुर्मर्देषु मित्रो वृणीते सृष्टं राजेवाजुर्यं क्षेमो न साधोः क्रतुर्न भद्रो भवत्सदाधिरोदाहव्यवाट् हस्ते ददानोऽनृम्ना विश्वान्यमे देवान् धान्गुहानिषेधन् भिदन्तीमत्र नरोधियन्धा हृदायत्तष्टान्मन्त्रा अशंसन् अजो नक्ष्यां धाधारपृथिवीं दस्तम्भ्यध्यां मन्त्रेभिः सत्यैः प्रियापदानि वश्वो निपाहि विश्वायुरग्ने गुहागुहं गाः या ईं जिगेदगुगोपवन्दमायः वसादधारामृतस्य प्रियेषु तन्युता सपन्त आधिद्वसो निप्रभवाचास्मै वियो वीरुत्सुरोदन्महित्वोत प्रजावोत प्रसूष्यन्तः चित्तिरपां धमे विश्वायुसद्मेव धीरासं मायचक्रुः ॐ शान्ति शान्ति शान्तिः। सहना भवतो सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः। ॐ सहना भवतो सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः।